नन्दमहं देवं कृष्णवर्णस्वरूपिणं धारणध्याननिष्णातम् अवधूतमहं भजे। ॐ नित्यानन्दाय गुरवे शिष्यसंसारहारिणे भक्तकार्यैकदेहाय नमस्ते चित्सदात्मने। निर्वासनं निराकाङ्क्षं सर्वदोषविवर्जितं निरालम्बं निरातङ्कं नित्यानन्दं नमाम्यहं। निर्ममं निरहङ्कारं समलोष्ठाश्मकाञ्चनं समदुःखसुखं धीरं ह्यवधूतं नमाम्यहम्। अविनाशिनमात्मानं ह्येकं विज्ञाय तत्त्वतः वीतरागभयक्रोधं नित्यानन्दं नमाम्यहम्। नाहं देहो न मे देहो जीवो नाहमहं हि चित् एवं विज्ञाय सन्तुष्टं ह्यवधूतं नमाम्यहम्। समस्तं कल्पनामात्रं ह्यात्मा मुक्तः सनातनः इति विज्ञाय सन्तृप्तं नित्यानन्दं नमाम्यहम्। ज्ञानाग्निदग्धकर्माणं कामसङ्कल्पवर्जितं हेयोपादेयहीनं तं ह्यवधूतं नमाम्यहम्। स्वभावेनैव यो योगी सुखं भोगं न वाञ्छति यदृच्छालाभसन्तुष्टं नित्यानन्दं नमाम्यहम्। नैव निन्दाप्रशंसाभ्यां यस्य विक्रियते मनः आत्मक्रीडं महात्मानं ह्यवधूतं नमाम्यहम्। नित्यं जाग्रदवस्थायां स्वप्नवद्योऽवतिष्ठते निश्चिन्तं चिन्मयात्मानं नित्यानन्दं नमाम्यहम्। द्वेष्यं नास्ति प्रियं नास्ति नास्ति यस्य शुभाशुभं भेदज्ञानविहीनं तं ह्यवधूतं नमाम्यहम्। जडं पश्यति नो यस्तु जगत्पश्यति चिन्मयं नित्ययुक्तं गुणातीतं नित्यानन्दं नमाम्यहम्। यो हि दर्शनमात्रेण पवते भुवनत्रयं पावनं जङ्गमं तीर्थं ह्यवधूतं नमाम्यहम्। सर्वपूज्यं सदा पूर्णं ह्यखण्डानन्दविग्रहं स्वप्रकाशं चिदानन्दं नित्यानन्दं नमाम्यहम्। निष्कलं निष्क्रियं शान्तं निर्मलं परमामृतम् अन्तःकरणवासिनं ह्यवधूतं नमाम्यहम्। योगपूर्णं तपोमूर्तिं प्रेमपूर्णं सुदर्शनं ज्ञानपूर्णं कृपामूर्तिं नित्यानन्दं नमाम्यहम्। ॐ गौणमुख्यावधूताली हृदयाम्बुजवर्ति यत् तत्रैपदं ब्रह्मतत्त्वं स्वमात्रमवशिष्यते। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। अतः सांकृतिर्भगवन्तम् अवधूतं दत्तात्रेयं परिसमेत्य पप्रच्छ भगवान् को अवधूतस्य का स्थितिः किं लक्ष्मा किं संसरणमिति तं होवाच भगवो दत्तात्रेयः परमकारुणिकः अक्षरत्वाद्वरेण्यत्वाद्धृतसंसारबन्धनात् तत्त्वमस्यादिलक्ष्यत्वादवधूत इतीर्यते। यो विलङ्घ्याश्रमान् वर्णानात्मन्येव स्थितः सदा अतिवर्णाश्रमी योगी अवधूतः स कथ्यते। तस्य प्रियं शिरः कृत्वा मोदो दक्षिणपक्षकः प्रमोद उत्तरः पक्ष आनन्दो गोष्पदायते। गोपालसदृशां शीर्षे नापि मध्ये न चाप्यधः ब्रह्मपुच्छं प्रतिष्ठेति पुच्छाकारेण कारयेत्। एवं चतुष्पथं कृत्वा ते यान्ति परमां गतिं न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः। स्वैरं स्वैरविहरणं तत्संसरणं सांबरा वा दिगम्बरा वा न तेषां धर्माधर्मौ न मेध्या मेधौ सदा सांग्रहण्येष्ट्याश्वमेधम् अन्तर्यागं यजते स महामखो महायोगः। कृत्स्नमेतच्चित्रं कर्म स्वैरन्निविकायेत्तन्महाव्रतं न समूढवल्लिप्यते। यथा रविः सर्वरसान् प्रभुङ्क्ते हुताशनश्चापि हि सर्वभक्षः तथैव योगी विषयान् प्रभुङ्क्ते न लिप्यते पुण्यपापैश्च शुद्धः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत्कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी न निरोधो न चोत्पत्तिर्न बद्धो न च साधकः न मुमुक्षुर्न वै मुक्त इत्येषा परमार्थता।
ऐहिकामुष्मिकव्रातसिद्धै मुक्तेश्च सिद्धये बहुकृत्यं पुरा स्यान्मे तत्सर्वमधुना कृतं तदेव कृतकृत्यत्वं प्रतियोगिपुरःसरम् अनुसन्दधदेवायम् एवं तृप्यति नित्यशः दुःखिनो ज्ञाः संसरन्तु कामं पुत्राद्यपेक्षया परमानन्दपूर्णोऽहं संसरामि किमिच्छया अनुतिष्ठन्तु कर्माणि परलोकयियासवः सर्वलोकात्मकः कस्मादनुतिष्ठामि किं कथं याचक्षतां ते शास्त्राणि वेदानध्यापयन्तु वा येत्राधिकारिणो मे तु नाधिकारो क्रियत्वतः निद्राभिक्षे स्नानशौचे नेच्छामि न करोमि च द्रष्टारश्चेत्कल्पयन्तु किं मे स्यादन्यकल्पनात् गुञ्जापुञ्जादिदह्येत नान्यारोपितवह्निना नान्यारोपितसंसारधर्मानेवमहं भजे शृण्वन् त्वज्ञाततत्त्वास्ते जानन् कस्मान् शृणोम्यहं मन्यन्तां संशयापन्ना न मन्येऽहमसंशयः विपर्यस्तो निदिध्यासे किं ध्यानमविपर्यये देहात्मत्वविपर्यासं न कदाचित् भजाम्यहम् अहं मनुष्य इत्यादिव्यवहारो विनाप्यमुं विपर्यासं चिराभ्यस्तवासनात्तोऽवकल्पते आरब्धकर्मणि क्षीणे व्यवहारो निवर्तते कर्मक्षये त्वसौ नैव शामे ध्यानः सहस्रतः विरलत्वं व्यवहृतेरिष्टं चेद्ध्यानमस्तु ते बाधिकर्मव्यवहृतिं पश्यन् ध्यायाम्यहं कुतः विक्षेपो नास्ति यस्मान्मे न समाधिस्ततो मम विक्षेपो वा समाधिर्वा मनसः स्याद्विकारिणः नित्यानुभवरूपस्य को मेऽत्रानुभवः पृथक् कृतं कृत्यं प्रापणीयं प्राप्तमित्येव नित्यशः व्यवहारो लौकिको वा शास्त्रीयो वान्यथापि वा ममाकर्तुरलेपस्य रथारब्धं प्रवर्तताम् अथवा कृतकृत्येऽपि लोकानुग्रहकाम्यया शास्त्रीयेणैव मार्गेण वर्तेऽहं मम का क्षतिः देवार्चनस्नानशौचभिक्षादौ वर्ततां वपुः तारं जपतु वाक्तत्वत्पठत्वाम्नायमस्तकं विष्णुं ध्यायतु धीर्यद्वा ब्रह्मानन्दे विलीयतां साक्ष्यहं किञ्चिदप्यत्र न कुर्वेनापि कारये कृतकृत्यतया तृप्तः प्राप्तप्राप्यतया पुनः तृप्यन्नेवं स्वमनसा मन्यते सौ निरन्तरं धन्योऽहं नित्यं स्वात्मानमञ्जसा वेद्मि धन्योऽहं ब्रह्मानन्दो विभाति मे स्पष्टं धन्योऽहं दुःखं सांसारिकं न वीक्षेद्य धन्योऽहं स्वस्याज्ञानं पलायितं क्वापि धन्योऽहं कर्तव्यं मे न विद्यते किञ्चित् धन्योऽहं प्राप्तव्यं सर्वमत्र सम्पन्नं धन्योऽहं तृप्तेर्मे कोपमा भवेल्लोके धन्योऽहं धन्यः पुनः पुनर्धन्यः अहो पुण्यं फलितं दृढम् अस्य पुण्यस्य सम्पत्तेरहो वयम् अहो ज्ञानमहो सुखम् अहो शास्त्रम् अहो गुरुः इति य इदमधीते सोऽपि कृतकृत्यो भवति सुरापानात् पूतो भवति स्वर्णस्तेयात् पूतो भवति ब्रह्महत्यात् पूतो भवति कृत्यात् पूतो भवति एवं विदित्वा स्वेच्छाचारपरो भूयात् ॐ सत्यमित्युपनिषत् ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः नित्यानन्दस्वामिने नमो नमः। आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वशिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षया गजिन्वथा आपो जनयथा च नः।
विश्वसमेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगथे आप्यायस्वमतिन्तमसोम विश्वाभिरूतिभिः भवानः सप्रथस्तमः सन्तेपयागुं सुसमुयन्तु वाजा संवृष्णियान्यभिमातिशाहः आप्यायमानो अमृताय सोमतिविश्रवागुस्युत्तमानि धिष्व क्राण्ण अकारिषन् जिष्णोरश्वस्य वाजिनः सुरभुनो मुखाकरत्प्रण आयुगुं शितारिषत् आदधिक्राश्रवसा पञ्चकृष्टी सूर्य इव ज्योतिषापस्ततान सहस्रसा शतसा वाज्यर्वा पृणक्तु मध्वासमिमावचागुंसि शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोर्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु न तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासु तत्संभरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्तरेयं स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चत्वगुंहसः अपैतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनश्यीयतागुं रयिः सचतान्नश्य चीपतिः परं मृत्यो अनुपरेहि पन्थां यस्ते स्व इतरो देवयानात् चक्षुष्मते शृण्वते ते एब्रवीमि मानः प्रजागुं रीरिषोमोत वीरान् वातं प्राणं मनसान्वारभामहे प्रजापतिं यो भुवनस्य गोपाकाय स्वाहेत्यवभृत उत्तमामाहुतिं जुहोति वरुणो वै जुम्बकः अन्तत एव वरुणमवयजते खलतेर्विक्लिधस्य शुक्लस्य पिङ्गाक्षस्य मूर्धं जुहोति एतद्वै वरुणस्य रूपं रूपेणैव वरुणमवयजते सुवर्णं घर्मं परिवेदवेनम् इन्द्रस्यात्मानन्दशधाचरन्तम् मदो पूर्णं दधाति मधव्यो सानीति एकधा ब्रह्मण उपहरति एकथैव यजमान आयुस्तेजो दधाति भवे नमः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवाशरव्यायातवतया नो रुद्रमृडय याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामि शृङ्गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुर्माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय च नमः पार्याय च वाद्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाभ्याय च नमः षष्ट्याय च भेन्याय च नमः सिकत्याय च प्रवाक्याय च सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम्
भूतामृतत्वस्येषानः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदम् आनन्दमहं देवं कृष्णवर्णस्वरूपिणं कारणध्याननिष्णातम् अवधूतमहं भजे। ॐ नित्यानन्दाय नमः। ॐ आनन्दाय नमः। ॐ नन्दनाय नमः। ॐ अनन्ताय नमः। ॐ अद्भुताय नमः। ॐ ईश्वराय नमः। ॐ ईश्वरपुत्राय नमः। ॐ ईश्वरस्वरूपाय नमः। ॐ ईश्वरचैतन्याय नमः। ॐ ईश्वरशब्दाय नमः। ॐ क्षेमवरदाय नमः। ॐ केदारवासाय नमः। ॐ काशीवासाय नमः। ॐ कैलासनिलयाय नमः। ॐ मुक्तानन्दाय नमः। ॐ नीलरत्नाय नमः। ॐ अग्निनेत्रप्रियाय नमः। ॐ शिवशक्तिरूपाय नमः। सर्वदेवानां रूपोऽयं प्रतिगृह्यता। नित्यानन्दाय।